आलोकादेवी त्वं विष्णुमाकृता पञ्चधारय मां देवी पवित्रं कुरु शासनम् ॐ पवित्रे वैष्णव्यो सवितुर्वः प्रसव उत्पूर्णां नक्षत्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्याते पवित्रपते पवित्रभूतस्य जगामः पुण्ये तच्चकेयम् ॐ सुचक्षामक्षेभ्यां भूया सर्गं सुवर्चमुखेन सुसुकर्णाभ्यां भूया महामये दिव्यतेजा समन्विते तिष्ठते विश्वावन्दे तेजो वृद्धिं कुरुष्व मे गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः सद्गुरुदेवाय नमः सद्गुरुदेव चरण कमलेभ्यो नमः स्तीनबन्धाक्षत पुष्पाणि आदाय हरि ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः मूका विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयामदेवा भद्रां पश्येमाक्षभिर्जाजतराः स्थिरैरङ्गैः सुष्ठुवा पुंसस्तानो भिर्व्यासेन महिदेवाहितं यदा